सन्नियम्येन्द्रियग्रामं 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 सर्वत्र समबुद्धयः सर्वत्र समबुद्धयः सर्वत्र समबुद्धयः सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव ते प्राप्नुवन्ति मामेव ते प्राप्नुवन्ति मामेव ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः सर्वभूतहिते रताः सर्वभूतहिते रताः सर्वभूतहिते रताः सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः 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 सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः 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 ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः।